श्री परमात्मने नमः। अखंड संसार के नायक भगवान, सभी के हृदय में वास करने वाले, भक्तों के नित्य हृदय में रमण करने वाले भगवान पीताम्बरधारी कृष्ण की वाग्मय मूर्ति श्रीमद् भागवत महापुराण का महात्म का द्वितीय अध्याय का आज मूल पाठ होने जा रहा है। आप सभी इसको देखें। ओम श्री परमात्मने नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। करचरणकृतं वा कायचं कर्मजं वा सवर्णनजं वा मानसं वा अपराधं विहितमविहितं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्धे श्रीमहादेव शम्भो। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम श्री परमात्मे नमः। श्रीमद्भागवत महापुराण का महात्म का दूसरा अध्याय। नारदवाच वृथा खेदयसे बाले अहो चिन्तातुरा कथं श्रीकृष्णचरणाम्भोजं स्मर दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकश्मलात् पालिता गोपसुन्दर्यः स कृष्णः क्वापि नो गतः। त्वं तु भक्तिः प्रिया तस्य सततं प्राणतोऽधिका। त्वया हूतस्तु भगवान् याति नीचगृहेष्वपि। सत्यादित्युगे बोध वैराग्यो मुक्तिसाधकौ कलौ तु केवला भक्तिर्ब्रह्मसायुज्यकारिणी। इति निश्चित्य चिद्रूपः सद्रूपां त्वां ससर्जः परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभाम्। बद्धाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा। त्वां तदाज्ञापयत् कृष्णो मद्भक्तान् पोषयेति च। अङ्गीकृतं त्वया तद्वै प्रसन्नो बुद्धरिस्तदा। मुक्तिं दासीं ददौ तुभ्यं ज्ञानवैराग्यकाविमौ। पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च। भूमो भक्तविपोषाय छायारूपं त्वया कृतं। मुक्तिं ज्ञानं विरक्तिं च सहकृत्वा गता भुवि। कृतादिद्वापरस्यान्तं महानन्देन संस्थिता। कलौ मुक्तिः क्षयं प्राप्ता पाखण्डामयपीडिता। त्वदाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा। स्मृता त्वयापि चात्रैव मुक्तिरायाति याति च। पुत्रीकृत्य त्वयैमौ च पार्श्वे स्वस्यैव रक्षितौ। उपेक्षातः कलौ मन्दौ वृद्धौ जातौ सुतौ तव। तथापि चिन्तां मुञ्चत्वामुपायं चिन्तयाम्यहम्। कलिना सदृशः कोऽपि युगो नास्ति वरानने। तस्मिंस्त्वां स्थापयिष्यामि गेहे गेहे जने जने। अन्यधर्मान् तिरस्कृत्य पुरस्कृत्य महोत्सवान्। तदा नाहं हरिर्दासो लोके त्वां न प्रवर्तये। त्वदन्विताश्च ये जीवा भविष्यन्ति कलाभिः। पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं। येषां चित्ते भवेद्भक्तिः सर्वदा प्रेमरूपिणी। न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः। न प्रेतो न पिशाचो वा राक्षसो वासुरोऽपि वा। भक्तियुक्तमनस्कानां स्पर्शनेन प्रभुर्भवेत्। न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणा। हरिर्हि साध्यते भक्त्या प्रमाणं तत्र गोपिकाः। नृणां जन्मसहस्रेण भक्तौ प्रीतिर्हि जायते। कलौ भक्तिर्भक्त्या कृष्णः पुरस्थितः। भक्तिद्रोहकराये च ते सीदन्ति जगत्त्रये। दुर्वासा दुःखमापन्नः पुरा भक्तविनिन्दकः।
विनिन्दकः अलं व्रतैरलं तीर्थैरलं योगैरलं मखैः अलं ज्ञानकथालापैर्भक्तिरेकैकमुक्तिदा। श्रुत्वाच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्य सा सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत्। भक्तिरुवाच अहो नारद धन्योऽसि विप्रीतिस्ते मयि निश्चला न कदाचिद्विमुञ्चामि चित्ते स्थास्यामि सर्वदा। कृपालुना त्वया साधो मत्पाधाद्वंसिता क्षणात् पुत्रयोश्चेतना नास्ति ततो बोधय बोधय। श्रुत्वाच तस्यावचः समाकर्ण्य कारुण्यं नारदो गतः तयोर्बोधनमारेभे कराग्रेण विमर्दयन् मुखं संयोज्य करणान्ते शब्दमुच्चैः समुच्चरन् ज्ञानप्रबुद्धतां शीघ्रं रे वैराग्यप्रबुद्धतां वेदान्तघोषैश्च गीतापाठैर्मुहुर्मुहुः बोध्यमानौ तदा तेन कथञ्चिच्युत्थितौ बलात् नेत्रैरनवलोकन्तौ जिभ्रन्तौ सालसाबुभौ वकवत्पलितौ प्रायः शुष्कप्रकाष्ठसमाङ्गकौ स्वच्छामौ तौ निरीक्ष्यैव पुनः स्वापपरायणौ ऋषिश्चिन्तातुरो जातः किं विधेयं मयेति च। अहो निद्रा कथं याति वृद्धत्वं च महत्तरं चिन्तयन्निति गोविन्दं स्मारयामास भार्गव। व्योमवाणी तदैवाभून् मारिषे खिद्यतामिति उद्यमः सफलस्तेयं भविष्यति न संशयः। एतदर्थं तु सत्कर्म सुरर्षे त्वं समाचर तत्ते कर्माभिधास्यन्ति साधवः साधुभूषणाः। सत्कर्मणि कृते तस्मिन् सनिद्रावृद्धतानयोः गमिष्यन्ति क्षणात् भक्तिः सर्वथा प्रसरिष्यति इत्याकाशवचः स्पष्टं तत्सर्वैरपि विश्रुतं। नारदो विस्मयं लेभे नेदं ज्ञातमिति ब्रुवन् नारदोवाच अनयाकाशवाण्यापि गोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत् तयोः क्व भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योमभाषया। श्रुत्वाच तत्तद्वावपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं विनिष्क्रम्य पृच्छन्मार्गे मुनीश्वरान् वृत्तान्तः श्रूयते सर्वैः किञ्चिन्निश्चित्य नोच्यते असाध्यं केचन प्रोचुर्दुर्जेयमिति चापरे मूकीभूतास्तथान्ये तु कियन्तस्तु पलायिताः। हाहाकारो महानासीत् त्रैलोक्ये विस्मयावह वेदान्तघोषैश्च गीतापाठैर्विबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठत्रैकं यदा उपायो नापरोऽस्तीति कर्णे कर्णे जपन्नराः कर्णे जपन् जनाः योगिना नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुमितरैरिह मानुषैः एवं ऋषिगणैः पृष्टैर्निर्णयोक्तं दुरासदं। ततश्चिन्तातुरः सोऽथ बदरीवनमागतः तपश्चरामि चात्रेति तदर्थं कृतनिश्चयः। तावद्ददर्श पुरतः सनकादीन् मुनीश्वरान् कोटिसूर्यसमाभासानुवाच मुनिसत्तमः। नारदवाच इदानीं भूरिभाग्येन भवद्भिः सङ्गमो भवत् कुमारा ब्रूवतां शीघ्रं कृपां कृत्वा ममोपरि। भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः पञ्चहायनसंयुक्ताः पूर्वेषामपि पूर्वजाः सदा वैकुण्ठनिलया हरिकीर्तनतत्पराः लीलामृतरसोन्मत्ताः कथामात्रैकजीविनः। हरिः चरणमेव हि नित्यं येषां मुखे वचः अतः कालसमादृष्टा जरायुष्मान्न बाधते येषां भ्रूभङ्गमात्रेण द्वारपालौ हरेः पुरा भूमौ निपतितौ सद्यो यत्कृपातः पुरं गतौ। अहो भाग्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरैः। अशरीरगिरोक्तं यत् तत्किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरं। भक्तिज्ञानविरागाणां सुखमुत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः। कुमारा ऊचुः मा चिन्तां कुरुदेवर्षे हर्षं चित्ते समावह
उपायः सुखसाध्योऽत्र वर्तते पूर्व एव हि अहो नारदधन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानामग्रणिर्योगभास्करः त्वयि चित्रं न मन्तव्यं भक्त्यर्थमनुवर्तिनी घटति कृष्णदासस्य भक्तेः संस्थापना सदा ऋषिभिर्बहवो लोके पन्थानः प्रकटीकृताः श्रमसाध्याश्च ते सर्वे प्रायः स्वर्गफलप्रदाः वैकुण्ठसाधकः पन्थाः सा तु गोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते तत्कर्म तव निर्दिष्टं व्योमवाचा तु यत्पुरा तदुच्यते तदुच्यते शृणुष्वाद्य स्थिरचित्तः प्रसन्नधीः द्रव्ययज्ञास्तपोयज्ञाय योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च ते तु सकर्मविसूचकाः सत्कर्मसूचको नूनं ज्ञानयज्ञः स्मृतो बुधैः श्रीमद्भागवतालापः स तु गीतः शुकादिभिः भक्तिज्ञानविरागाणां तद्घोषेण बलं महत् व्रजिष्यन्ति द्वयोः कष्टं सुखं भक्तिर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वनेः कलर्दोषा इमे सर्वे सिंहशब्दाद्वृका इव ज्ञानवैराग्यसंयुक्ता भक्तिप्रेमरसावहा प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति नारदवाच वेदवेदान्तघोषैश्च गीतापाठैः प्रबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठत्तिकं यदा श्रीमद्भागवतालापात् तत्कथं बोधमेष्यति तत्कथासु तु वेदार्थः श्लोके श्लोके पदे पदे चिन्तन्तु संशयमिह्येनं भवन्तो मोघदर्शनाः विलम्बो नात्र कर्तव्यः शरणागतवत्सलाः कुमाराऊचुः वेदोपनिषदां साराज्जाता भागवती कथा अत्युत्तमा ततो भाति पृथग्भूता फलाकृतिः आमूलाग्रं रसशिष्टन्नास्ते न स्वाद्यते यथा स भूयः समं पृथग्भूतः फले विश्वमनोहरः यथा दुग्धे स्थितं सर्पिर्न स्वादायोपकल्पते पृथग्भूतं हि तद्गव्यं देवानां रसवर्धनम् इच्छूणामपि मध्यान्तं शर्करा व्याप्य तिष्ठति पृथग्भूता च सामिष्ठा तदा भागवती कथा इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितं वेदान्तवेदसुस्नाते गीतायाः विकर्तरे परितापवती व्यासे मुह्यत्यज्ञानसागरे तदा त्वया पुरा प्रोक्तं चतुश्लोकसंविदं तदीयश्रवणात् सद्यो निर्बाधो बादरायणः तत्र ते विस्मयः केन यतः प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनं नारदुवाच यद्दर्शनं च विनिहन्त्यशुभानि सद्यः श्रेयस्तनोति भवदुःखदवार्धितानां निःशेषशेषमुखगीतकथैकपानाः प्रेमप्रकाशकृतये शरणं गतोऽस्मि भाग्योदयेन बहुजन्मसमर्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमदान्धकार नाशं विधाय हि तदोदयते विवेकः भाग्योदयेन बहुजन्मसमर्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमदान्धकार नाशं विधाय हि तदोदयते विवेकः। जय जय श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये कुमार नारद संवादो नाम द्वितीयोत्सवः। बोली भागवत भगवान की जय। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। तृतीयोऽध्यायः। नारदोवाच
ज्ञानयज्ञं करिष्यामि शुकशास्त्रकथोज्ज्वलं भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नतः कुत्र कार्यो मया यज्ञः स्थलं तद्वाच्यतामिह महिमा शुकशास्त्रस्य वक्तव्यो वेदपारगैः यद्भिर्दिवसै श्राव्या श्रीमद्भागवती कथा कोविदिस्तत्र कर्तव्यो ममेदं ब्रुवतामितः। कुमारावुचुः शृणु नारद वक्ष्यामो विनम्राय विवेकिने गङ्गाद्वारसमीपे तु तटमानन्दनामकं नाना ऋषिगणैर्जुष्टं देवसिद्धनिषेवितं नानातरुलताकिरणं नवकोमलवालुकं रम्यमेकान्तदेशस्थं हेमपद्मसुसौरभं यस्समीपस्थजीवानां वैरं चेतसेन स्थितं ज्ञानयज्ञस्त्वया तत्र कर्तव्यो ह्यप्रयत्नतः अपूर्वरसरूपा च कथा तत्र भविष्यति पुनःस्थलं निर्बलं चैव जराजेन कलेवरं तद्वयं च पुरस्कृत्य भक्तिस्तत्रागमिष्यति यत्र भागवती वार्ता तत्र भक्त्यादिकं व्रजेत् कथाशब्दं समाकर्ण्य तत्रिकं तरुणायते श्रुत्वाच एवमेवमुक्त्वा कुमारास्ते नारदेन समं गतः गङ्गातटं समाजग्मुः कथापानाय सत्वराः यदा यातास्ततं ते तु तदा कोलाहलोऽप्यभूत् भूर्लोके देवलोके च ब्रह्मलोके तथैव च श्रीमद्भागवतपीयूषपानाय लसलम्पटाः धावन्तोऽप्यायौ सर्वे प्रथमं ये च वैष्णवाः भृगुर्वसिष्ठश्रवणश्च गौतमो मेधातिथिर्देवलदेवरातौ रामस्तथा गाधिसुतश्च शाकलो मृकण्डुपुत्रा त्रिजपिप्पलादाः योगेश्वरौ व्यासपराशरौ च छायाशुको जलिजन्मुख्याः सर्वेऽप्यमी मुनिगणाः सह पुत्रशिष्याः स्वस्त्रीभिरायुरतिप्रणयेन युक्ताः वेदान्तानि च वेदाश्च मन्त्रास्तन्त्राः समूर्तयः दशसप्तपुराणानि षड्शास्त्राणि तथा ययोः गङ्गाद्याः सरितस्तत्र पुष्करादिशरांसि च क्षेत्राणि च दिशः सर्वा दण्डकादिवनानि च नगादयो ययुस्तत्र देवगन्धर्वदानवाः गुरुत्वा तत्र नायातान् भृगुः सम्बोध्य चानयत् न दीक्षिता नारदेनाथ दत्तमासनमुत्तमं कुमारा वन्दिताः सर्वैर्निषेधुः कृष्णतत्पराः वैष्णवाश्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः मुखभागे स्थितास्ते च तदग्रे नारदः स्थितः एकभागे ऋषिगणास्तदन्यत्र दिवौकसाः वेदोपनिषदोऽन्यत्र ततीर्थान्यत्र स्त्रियोऽन्यतः जयशब्दो नमः शब्दः शङ्खशब्दस्तथैव च चूर्णलाजाप्रसूनानां निक्षेपः सुमहानभूत् विमानानि समारुह्य क्रियन्तो देवनायकाः कल्पवृक्षप्रसूनैस्तान् सर्वांस्तत्र समाकिरन् श्रुत्वाच एवं तेष्वेव चित्तेषु श्रीमद्भागवतस्य च माहात्म्यमुचिरे स्पष्टं नारदाय महात्मने कुमारावुचुः अथ ते वर्णतेऽस्माभिर्महिमा शुकशास्त्रजः यस्य श्रवणमात्रेण मुक्तिः करतले स्थिता सदा सेव्या श्रीमद्भागवती कथा यस्याः श्रवणमात्रेण हरिचित्तं समाश्रयेत् ग्रन्थोऽष्टादशसहस्रो द्वादशस्कन्धसंहितः परीक्षित्सुखसंवादः शृणु भागवतं च तत् तावत् संसारचक्रेऽस्मिन् भ्रमते ज्ञानतः पुमान् यावत् कर्मकरणगता नास्ति शुकशास्त्रकथा क्षणं किं श्रुतैर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहैः एकं भागवतं शास्त्रं मुक्तिदानेन गर्जति कथा भागवतस्यापि नित्यं भवति यद्गृहे तद्गृहं तीर्थरूपं हि वसतां पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च शुकशास्त्रकथायाश्च कलां नार्हन्ति षोडशीं तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधनाः
यावन्न श्रूयते सम्यक् श्रीमद्भागवतं नरैः न गंगा न गया काशी पुष्करं न प्रयागकं शुकशास्त्रकथायाश्च फलेन समतां नयेत्। श्लोकार्धं श्लोकपादं वा नित्यं भागवतोद्भवं पठस्व स्वमुखेनैव यदिच्छसि परां गतिं। वेदादिर्वेदमाता च पौरुषं सूक्तमेव च त्रयी भागवतं चैव द्वादशाक्षर एव च। द्वादशात्मा प्रयागस्य कालः संवत्सरात्मकः ब्राह्मणाश्चाग्निहोत्रं च सुरभिर्द्वादशी तथा। तुलसी च वसन्तश्च पुरुषोत्तम एव च एतेषां तत्त्वतः प्राज्ञैर्न पृथग्भाव एष्यते। यश्च भागवतं शास्त्रं वाचयेदर्थतो निशं जन्मकोटिकृतं पापं नश्यते नात्र संशयः। श्लोकार्धं श्लोकपादं वा पठेत् भागवतं च यः नित्यं पुण्यमवाप्नोति। राजसूयाश्वमेधयोः उक्तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसीपोषणं चैव धेनूनां सेवनं समम्। अन्तकाले तु येनैव श्रूयते सुखशास्त्रवाग् प्रीत्या तस्यैव वैकुण्ठं यो गोविन्दोऽपि प्रयच्छति। हेमसिंहयुतं चैतद्वैष्णवाय ददाति च कृष्णेन सह सायुज्यं स पुमान् लभते ध्रुवम्। आजन्ममात्रमपि येन शठेन किञ्चिन् चित्तं विधाय सुखशास्त्रकथा न प्रीता। चाण्डालवच्च खरवत्वत् तेन नीतं मिथ्या स्वजन्म जननी जनिदुःखभाजाः। जीवच्छवो निगदितः स तु पापकर्मा येन श्रुतं सुखकथावचनं न किञ्चित्। दिक्तं नरं पशुसमं भुवि भार रूपमेवं वदन्ति दिव्यदेव समाजमुख्याः। दुर्लभैव कथालोके श्रीमद्भागवतोद्भवा कोटिजन्मसमुत्थेन पुण्येनैव तु लभ्यते। तेन योगनिधे धीमन् श्रोतव्या सा प्रयत्नतः। दिनानां नियमो नास्ति सर्वदा श्रवणं मतं। सत्येन ब्रह्मचर्येण सर्वदा श्रवणं मतम्। अशक्यत्वात् खलु बोध्यो विशेषोऽत्र शुकाज्ञया। मनोवृत्तिजयश्चैव नियमाचरणं तथा दीक्षा कर्तुमशक्यत्वात् सप्ताहश्रवणं मतं। श्रद्धातः श्रवणे नित्यं माघे तावद्वद्धि यत्फलं तत्फलं शुकदेवेन सप्ताहश्रवणे कृतं। मनसश्च जयाद्रोहात् पुंसां चैवायुषा क्षयात् कलिर्दोषबहुत्वाच्च सप्ताहश्रवणं मतं। यत्फलं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं सप्ताहश्रवणे लभेत। यज्ञाद् गर्जति सप्ताहो गर्जति व्रतात् तपसो गर्जति प्रोच्चैस्तीर्था नित्यं हि गर्जति। योगाद् गर्जति सप्ताहो ध्यानाच्च गर्जति किं ब्रूमो गर्जनं तस्य रे गर्जति। शौनकुवाच साश्चर्यमेतत्कथितं कथानकं ज्ञानादिधर्मान् विगणय्य साम्प्रतं। निःश्रेयसे भागवतं पुराणं जातं कुतो योगविदादिसूचकं। सूतुवाच यदा कृष्णोद्धरां त्यक्त्वा स्वपदं गन्तुमुद्यतः एकादशं परिष्वत्याप्युद्धवो वाक्यमब्रवीत्। उद्धव उवाच त्वं तु यास्यसि गोविन्द भक्तकार्यं विधाय च मच्चित्ते महती चिन्ता तां श्रुत्वा सुखमावह। आगतोऽयं कलिर्घोरो भविष्यन्ति पुनः खलाः तत्सङ्गेनैव सन्तोऽपि गमिष्यन्त्युग्रतां यदा। तदा भारवती भूमिर्गोरूपेयं कमाश्रयेत् अन्यो न दृश्यते त्राता तत्तः कमललोचना। अतः सस्तु दयां कृत्वा भक्तवत्सलमाव्रज भक्तार्थं सगुणो जातो निराकारोऽपि चिन्मयः। त्वद्वियोगेन ते भक्ताः कथं स्थास्यन्ति भूतले निर्गुणोपासने कष्टमतः किञ्चित् विचारय। इत्युद्धववचः श्रुत्वा प्रभासे चिन्तयद्धरिः
भक्तावलम्बनार्थाय किं विधेयं मयेति च स्वकीयं यद्भवेत्तेजस्तच्च भागवते दधात् तिरोधाय प्रविष्टोऽयं श्रीमद्भागवतार्णवं तेनेयं वाङ्मयी मूर्तिः प्रत्यक्षा वर्तते हरेः सेवनात् श्रवणात् पाठात् दर्शनात् पापनाशिनी सप्ताहश्रवणं तेन सर्वेभ्योऽप्यधिकं कृतं साधनानि तिरस्कृत्य कलौ धर्मोऽयमीरितः दुःखदारिद्र्यदौर्भाग्य पापप्रक्षालनाय च कामक्रोधजार्थं हि कलौ धर्मोऽयमीरितः अन्यथा वैष्णवी माया देवैरपि दुस्त्यजा कथं त्याज्या भवेत् पुंभिः सप्ताहोतः प्रकीर्तितः श्रुतुवाच एवं नगाः श्रवणोरुधर्मे प्रकाश्यमाने ऋषिभिः सभायाम् आश्चर्यमेकं समभूत् तदानीं तदुच्यते संशृणुशौनकत्वं भक्तिः श्रुतौ तौ तरुणौ गृहीत्वा प्रेमैकरूपा सहसा विराशेत् श्रीकृष्ण गोविन्द हरे मुरारे नाथेति नामानि मुहुर्वदन्ति तां चागतां भागवतार्थभूषाम् सुचारुवेषां ददृशुः सदस्याः कथं प्रविष्टा कथमागतोऽयं मध्ये मुनीनामिति तर्कयन्तः ऊचुः कुमारा वचनं तदानीं कथार्थतो निष्पतितादुनेयम् एवं गिरः ससुता निशम्य सनत्कुमारं निजगादनम्रा भक्तिरुवाच भवद्भिरद्यैव कृतास्मि पुष्टा कलिप्रनष्टापि कथारसेन क्वाहं तु तिष्ठाम्यधुना ब्रुवन्तु ब्रह्मा इदं तां गिरिमुचरे ते भक्तेषु गोविन्दस्वरूपकर्त्री प्रेमैकधत्री भवरोगहन्त्री सा त्वं च तिष्ठस्व स्वधैर्यसंश्रया निरन्तरं वैष्णवमानसानि ततोऽपि दोषाः कलिजायिमे त्वां द्रष्टुं न शक्तः प्रभवोऽपि लोके एवं तदाज्ञावसरेऽपि भक्तिस्तदा निषण्णा हरिदासचित्ते सकलभुवनमध्ये निर्धनास्तेऽपि धन्या निवसति हृदि येषां श्रीहरिर्भक्तिरेका हरिरपि निजलोकं सर्वथा तो विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपनद्धा ब्रूमोद्यते किमधिकं महिमानमेवं ब्रह्मात्मकस्य भुवि भागवताभिधस्य यत्संश्रयान्निगदितो लभते सुवक्ता श्रोतापि कृष्णसमतामलमन्यधर्मैः जय जय श्रीमद्भागवत जय जय श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये भक्ति कष्ट निवर्तनम नाम तृतीयोत्सवा बोले भागवत भगवान की जय। कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। सूतुवाच अथ चतुर्थोऽध्यायः। सूतुवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाने घनश्यामः पीतवासा मनोहरः काञ्चीकलापरुचिरो लसन्मुकुट कुण्डलः त्रिभङ्गललिताश्चारु कौस्तुभेन विराजितः कोटिमन्मथलावर्ण्यो हरिश्चन्दनचर्चितः परमानन्दचिन्मूर्तिर्मधुरो मुरलीधरः अविवेश भक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कथाश्रवणार्थं ते गूढरूपेण संस्थिता तदा जय जय जया रावो सरसपुष्टिरैरलौकिकी चन्द्रचूर्णप्रसूनवृष्टिश्च मुहुशङ्खरवोऽप्यभूत् तत्सभा संस्थितानां च देहगेहातात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्योऽद्य विलोकितो मया मूढासठा ये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो नृलोके ननु नास्ति किञ्चित् चित्तस्य शोधाय कलौ पवित्रम्
अगौघविध्वंसकरं तथैव कथासमानं भुवि नास्ति चान्यत् के विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः कुमारावुचुः हे मानवाः पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गगाः क्रोधाग्निदग्धा कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीना पितृमातृदूषका तृष्णाकुलाश्चाश्रमधर्मवर्जिताः ये दाम्भिकामत्सरिणोऽपि हिंसकाः सप्ताहयज्ञेन कलौ पुनन्ति ते पञ्चोग्रपापाश्छलछद्मकारिणः क्रूराः पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति शठा हठेन ये परस्वपुष्टा मलिना दुराशया सप्ताहयज्ञेन कलौ पुनन्ति ते अत्र ते कीर्तयिष्याम इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते तुङ्गभद्रातटे पूर्वमभूत्पत्तनमुत्तमं यत्र वर्णाः स्वधर्मेण सत्यसत्कर्मतत्पराः आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः कसरौतिस्मारतेषु निष्णातो द्वितीयैव भास्करः भिक्षुको वित्तवान् लोके तत्प्रिया दुन्दली स्मृता स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा लोकवार्तारता क्रूरा प्रायशो बहुजल्पिका शूरा च गृहकृत्येषु कृपणा कलहप्रिया एवं निवसतो प्रेम्णा दम्पत्योरमाणयोः अर्थाः कामस्तयोरासन्ना सुखाय गृहादिकं पश्चाद्धर्मसमारब्धास्ताभ्यां सन्तानहेतवे गो भूहिरण्यवासांसि दीनेभ्यो यच्छता सदा धनार्थं धनमार्गेण ताभ्यां नीतं तथापि च पुत्रो नापि वा पुत्रे तदस्यन्तातुरो भृशं एकदा साधुजो दुःखात् गृहं त्यक्त्वा वनं गतः मध्याह्ने त्रिशतो रजातस्तडागं समुपेयवान् पीत्वा जलं निषण्णस्तु प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो यावस्तदन्तिकं नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरा यतिरुवाच कथं रोदिषि विप्रत्वं का ते चिन्तावलीयसि वद त्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणं ब्राह्मणोवाच किं ब्रवीमि ऋषे दुःखं पूर्वपापेन सञ्चितं मदीयः पूर्वजास्तोऽयं कवोष्णमुपभुञ्जते मद्दत्तं नैव गृह्णन्ति प्रीत्या देवादुजातयः प्रजा दुःखेन शून्योऽहं प्राणास्त्यक्तुमिहागतः धिग्जीवितं प्रजाहीनं धिग्गृहं च प्रजां विना दिग्धनं च अनपत्यस्य धिक्कुलं सन्ततिं विना पाल्यते या मया धेनु सा वन्ध्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि वन्ध्यत्वमाश्रयेत् यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भाग्यस्यानपत्यस्य किमतो जीवितेन मे इत्युक्त्वा सारुरोधोच्चैस्तत्पार्श्वं दुःखपीडितः तदा तस्य यतेश्चित्ते करुणाद्भूद्गरीयसे तद्भालाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यतिः पश्चात् विप्रमुचे सविस्तरं यतिरुवाच मुञ्चाज्ञानं प्रजारूपं बलिष्ठाकर्मणो गते विवेकं तु समासाद्य त्यज संसारवासनां शृणु विप्रमयातेद्य प्रारब्धं तु विलोकितं सप्तजन्मावधि तव पुत्रो नैव च सन्ततेः सगरो दुःखमवापाङ्गः पुरा तथा रेमुञ्चाद्य कुटुम्बाशां सन्न्यासे सर्वथा सुखं ब्राह्मणोवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चेत् त्यजाम्यहं प्राणास्त्वदग्रे शोकमूर्छितः पुत्रादिसुखहीनोऽयं मम सन्न्यासः शुष्क एव हि गृहस्थः सरसो लोके पुत्रपौत्रसंवितः इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः चित्रकेतुर्गतः कष्टं विधिलेखविमार्जनात् न
हस्यसि सुखं पुत्राद्यथा दैव हतोद्यमः अतो हटेन युक्तोऽसि हर्तितं किं वदाम्यहं तस्याग्रहं समालोक्य फलमेकं स दत्तवान् इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति सत्यं शौचं दयादानमेकभक्तं तु मेकभक्तं तु भोजनं वर्षावधिस्तया कार्यं तेन पुत्रोऽति निर्मलः एवमुक्त्वा योगी विप्रस्तु गृहमागतः पत्न्याः पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित् तरुणी कुटिला तस्य सख्याग्रे च रुरोधः अहो चिन्ता मम उत्पन्ना फलं चाहं न भक्षये भक्षेण गर्भा स्यात् गर्भेणोदरविद्ये वृद्धिता स्वल्पभक्षं कदा ततो शक्तिर्गृहकार्यं कथं भवेत् दैवात् घाटी व्रजेत् ग्रामे पलायेत् गर्भणी कथं शुकवन्निवसेत् गर्भस्थं कुक्षे कथमुत्सृजेत् तिर्यक्चेदागते चेदागतो गर्भस्तदा मे मरणं भवेत् प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे मन्दायां मयि सर्वस्वं ननान्दा संहरेत्तदा सत्यशौचादि नियमो दुराराध्यः सदृश्यते लालने पालने दुःखं प्रसूतायाश्च वर्तते वन्ध्या वा विधवा नारी सुखनी चेति मे मतिः एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्या पृष्टं फलं भुक्तं भुक्तं चेति तयेरितम् एकदा भगिनी तस्यात् तद्गृहं स्वेच्छया गता तदग्रे कथितं सर्वं चिन्तयेऽहं महतीहि मे दुर्बला तेन दुःखेन ह्यनुजे करवाणि किं सा ब्रवीन् मम गर्भोऽस्ति तं दास्यामि प्रसूतितः तावत् कालं सगर्भेण गुप्ता तिष्ठगृहे सुखं वित्तं त्वं मम मत्पतिर्यच्छ स ते दास्यति बालकं षाड्मासिको मृतो बालिति लोको वदिष्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे फलमर्पयदेन वै त्वं परीक्षार्थं तु साम्प्रतं तदाचरितं सर्वं तथैव स्त्री स्वभावतः कालेन सा नारी प्रसूता बालकं तदा आनीय जनको बालं रहस्ये धुन्दलीं ददौ तया च कथितं भर्त्रे प्रसूतः सुखमर्भकः लोकस्य सुखमुत्पन्नमात्मदेव प्रचोदयात् तदौ दानं दुजातिभ्यो जातकर्म विधाय च गीतवादित्रघोषोद्भूत तद्वारे मङ्गलं बहु भर्तुरग्रे बब्रवीद्वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्येन निर्दुग्धः कथं पुष्णामि बालकम् मस्वसुश्च प्रसूताया मृतो बालस्तु वर्तते तामाकार्य गृहे रक्षा सातेर्भं पोषयिष्यति पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे द्वे पुत्रस्य धुन्धुकारीति नाम मात्रा प्रतिष्ठितं त्रिमासे निर्गते चाथ साधेनु सुविर्भकम् सर्वांगसुंदरम दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमादधे मत्वाश्चर्यं जनाः सर्वे दिदीक्षार्थं समागताः भाग्योदयोऽधुना जात आत्मदेवस्य पश्यत धन्वा बालः प्रसूतस्तु देवरूपीति कौतुकं न ज्ञानं तद्रहस्यं तु केनापि विधियो गतः गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाकरोत् कालेन तौ जातौ तरुणौ तनया बुभौ गोकर्णः पण्डितो ज्ञानी धुन्धुकारी महाखलः स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्धितः दुष्परिग्रहकर्ता च शवहस्तेन भोजनं चौरः सर्वजनद्वेषी परवेश्मप्रदीपकः लालनायार्भकान् धृत्वा सद्यः कूपे न्यपातयत् हिंसकः शस्त्रधारी च दीनान्धानां प्रपीडकः चाण्डालाभिरतो नित्यं पाशहस्तः स्वसङ्गतः तेन वैश्यासु कुसङ्गेन पित्रं वित्तं तु नाशितम् एकदा पितरौ ताड्य पात्राणि स्वयमाहरत् तत्पिता कृपणः प्रोच्चैर्धनहीनो रोधः वन्ध्यत्वं तु समीचीनं कुपुत्रो दुःखदायकः त्वतिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्राणास्त्यजामि दुःखेन कष्टं मम संस्थितं तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन् असारः खलु संसारो दुःखरूपी विमोहकः
सुतः कस्य धनं कस्य स्नेहः वा ज्वलते निशं न चेन्द्रस्य सुखं किञ्चिन्न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः मुञ्चाज्ञानं प्रजारूपं मोहतो नरकेश गतिः निपतिष्यन्ति ते देहोऽयं सर्वं त्यक्त्वा वनं व्रज तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता ब्रवीत् किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम् अन्धकूपे स्नेहपाशे बद्धा पङ्गुरहं शठा कर्मणा पतितो नूनं मामुद्धर दयानिधे गोकर्ण उवाच देहेऽस्थिमांशरुधिरे भीमतिं त्यजत्वं जायासुतादिषु सदा ममतां विमुञ्च पश्यानिशं जगदिदं क्षणभङ्गनिष्ठन् वैराग्यरागरसिको भवभक्तिनिष्ठः वैराग्यरागरसिको भवभक्तिनिष्ठः धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्य साधुपुरुषान् जहि कामतृष्णाम् अन्यश्च दोषगुणचिन्तनमाशु मुक्त्वा सेवाकथारसमहो नितरां पिबत्वम् एवं श्रुतोक्तिवशतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गतषष्टिवर्षः युक्तो हरेरनुदितं परिचर्ययासौ श्रीकृष्णवापनियतं दशमस्य पाठा श्रीकृष्णमापनियतं दशमस्य पाठात् जय जय श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये विप्रमोक्षो नाम चतुर्थोत्सव। बोली भागवत भगवान की जय। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः। श्रीकृष्णार्पणमस्तु। यदक्षरं पदभ्रष्टं मात्राहीनं च भवेत् तत्सर्वं क्षमतां देव प्रसीद परमेश्वर प्रसीद परमेश्वर। बोली भागवत भगवान की जय।